श्रीसूर्याष्टोत्तरशतनामस्तोत्रम्। अरुणाय शरण्याय करुणारससिन्धवे असमानबलायार्तरक्षकाय नमो नमः। आदित्यायादिभूताय अखिलागमवेदिने अच्युतायाखिलज्ञाय अनन्ताय नमो नमः। इनाय विश्वरूपाय इज्यायेन्द्राय भानवे इन्दिरामन्दिराप्ताय वन्दनीयाय ते नमः। ईशाय सुप्रसन्नाय सुशीलाय सुवर्चसे वसुप्रदाय वसवे वासुदेवाय ते नमः। उज्ज्वलायोग्ररूपाय ऊर्ध्वगाय विवस्वते उद्यत्किरणजालाय हृषीकेशाय ते नमः। ऊर्जस्वलाय वीराय निर्णयाय जयाय च ऊरुध्वजाभावरूपयुक्तसारथये नमः। ऋषिवन्द्याय ऋग्घन्त्रे ऋक्षचक्रचराय च ऋजुस्वभावचित्ताय नित्यस्तुत्याय ते नमः। ऋकारामातृकावर्णरूपायोज्ज्वलतेजसे ऋक्षाधिनाथमित्राय पुष्कराक्षाय ते नमः। लुप्तदन्ताय शान्ताय कान्तिदाय घनाय च कनत्कनकभूपाय खद्योताय नमो नमः। लूनिताखिलदैत्याय सत्यानन्दस्वरूपिणे अपवर्गप्रदायार्तशरण्याय नमो नमः। एकाकिने भगवते सृष्टिस्थित्यन्तकारिणे गुणात्मने घृणिभृते बृहते ब्रह्मणे नमः। ऐश्वर्यदाय शर्वाय हरिदश्वाय शौरये दशदिक्सम्प्रकाशाय भक्तवश्याय ते नमः। ओजस्कराय जयिने जगदानन्दहेतवे जन्ममृत्युजराव्याधिवर्जिताय नमो नमः। औच्छस्थानसमारूढरथस्थायासुरारये कमनीयकरायाब्जवल्लभाय नमो नमः। अन्तर्बहिः प्रकाशाय अचिन्त्यायात्मरूपिणे अच्युतायामरेशाय परस्मै ज्योतिषे नमः। अहस्कराय रवये हरये परमात्मने तरुणाय वरेण्याय ग्रहाणां पतये नमः। ॐ नमो भास्करायादिमध्यान्तरहिताय च सौख्यप्रदाय सकलजगतां पतये नमः। नमः सूर्याय कवये नमो नारायणाय च नमो नमः परेशाय तेजोरूपाय ते नमः। ॐ श्रीं हिरण्यगर्भाय ॐ ह्रीं सम्पत्कराय च ॐ ऐं इष्टार्थदात्रे च प्रसन्नाय नमो नमः। श्रीमते श्रेयसे भक्तकोटिसौख्यप्रदायिने निखिलागमवेद्याय नित्यानन्दाय ते नमः। यो मानवः सन्ततमर्कमर्चयन् पठेत् प्रभाते विमलेन चेतसा। इमानि नामानि च तस्य पुण्यम् आयुर्धनं धन्यमुपैति नित्यम्। इमं स्तवं देववरस्य कीर्तयेत् शृणोति योऽयं सुमनाः समाहितः। समुच्यते शोकदवाग्निसागरात् लभेत सर्वान् मनसो यथेप्सितान्। इति श्रीसूर्याष्टोत्तरशतनामस्तोत्रम्।